नमो वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः एकदादधिविमाधकारिणि मातरं समुपसेदिवान् भवान् स्तन्यलोलुपगया निवारयन्नङ्गमेत्यभविवान् पयोधरौ अर्धपीदककुजकुट्मले त्वयि सिग्धहासमधुराननाम्बुजे दुग्धमीश जहने परिश्रुतं दग्धुमाशु जननीजगामदे सामिपदरसभङ्गसङ्गद क्रोधभारपरिभूतचेतसां मन्ददन्दमुपगृह्य पाडितं कन्ददेव दधिभाजनं त्वया उच्चध्वनिदमुच्चकैस्तदाम् सन्निशं समादृदा त्वच्यशोभिसरवल्दर्शसा सद्य एव गधि विस्तृतं क्षिदौ वेदमार्गपरिमार्गितं जुषा त्वामवीक्ष परिमार्गयन्त्यसौ सन्ददर्श सुकृदिखले त्वां रहिष्य बदभीरिभावनाभासुरानन सरोजमाशु सा रोषरूषिदमुखी सखी पुरो बन्धनाय रशनम् उपाददे बिन्दुमिच्छदियमेव सज्जनस्तम् भवन्तमयि बन्धुमिच्छति सा नियुज्य द्यङ्गुलोनमखिलम् किलैक्षद विस्मितोस्मितसखीजनेक्षिताम् स्विसन्नवपुषम् निरीक्षताम् नित्यमुक्तवपुरप्यहोहरे बन्धमेव कृपयान्वमन्मुनधा दा। स्थीयतम् चिरमुलूखले खले, खले त्यागदा भवनमेव सायद प्राक्लूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवस्थिता यद्यपाशसुगमविभो भवान् संयद किमु सभाषयानया एवमादिदिविजयि वा अभिष्टुतो वादनाथ गदा सर्वत्र गोविन्दनामसङ्कीर्तनम् 고민다 빈다. 고민다